संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में आपने संस्कृत संभाषण का अभ्यास किया। अगले कई पाठों में हम संस्कृत व्याकरण का भी अभ्यास करेंगे। येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तम् तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। व्याकरणशास्त्रं प्रवेष्टुमुद्युक्तानां भवतां भवतीनां च हार्दं स्वागतं व्याहरामि। इह देशे बहवः वैयाकरणाः बभूवुः। संस्कृते वैदिकाः लौकिकाश्च इति शब्दाः द्विविधाः। वैदिकशब्दानां व्युत्पादनार्थमेव केचन वैयाकरणाः प्रवृत्ताः। लौकिकशब्दानां व्युत्पादनार्थमेव अपरे वैयाकरणाः प्रवृत्ताः। किन्तु लौकिकं वैदिकं च शब्दं व्युत्पादयितुं प्रवृत्तः भगवान् पाणिनिः। अतः पाणिनीयव्याकरणविषये एव किञ्चित् वक्तुमहम् इच्छामि। भगवान् पाणिनिः अष्टाध्यायीं रचयामास। यस्याम् अष्टाध्याय्याम् अष्टौ अध्यायाः, एकैकस्मिन्नपि अध्याये चत्वारः पादाः, एकैकस्मिन्नपि पादे कतिचन सूत्राणि सन्ति। आहत्य किञ्चिन्न्यून 4,000 सूत्राणि भवन्ति। अनन्तरं च भगवान् वररुचिः वार्तिकानि रचयामास। प्रायः 5,000 अधिकानि वार्तिकानि सन्ति। वार्तिकानि सूत्राणां व्याख्यानार्थमपि प्रवृत्तानि। पाणिनिना यानि लक्ष्याणि त्यक्तानि तेषां लक्ष्याणां संस्कारार्थमपि कानिचन वार्तिकानि प्रवृत्तानि। अनन्तरं च भगवान् पतञ्जलिः इह देशे आविर्बभूव, यस्य नाम इदानीं सर्वे अपि सश्रद्धं स्मरन्ति। सः महाभाष्यं रचयामास। अद्यत्वे महाभाष्यत्वेन व्यवहारः पतञ्जलिना रचितस्य ग्रन्थस्यैव। अतः वैयाकरणाः सगर्वं साभिमानं कथयन्ति महाभाष्यं व्याकरणशास्त्रे एव। अन्येषु शास्त्रेषु सन्ति भाष्यानि, शाङ्करभाष्यं, रामानुजीयभाष्यं, माध्वभाष्यं, शाबरभाष्यम् इति व्यवह्रियते। कुत्रापि महाभाष्यत्वेन व्यवहारः तत्र नास्ति। किन्तु तेषां भाष्याणाम् अवहेलने मम तात्पर्यं न, किन्तु महाभाष्यत्वेन व्यवहारः इह देशे एकस्यैव अस्य ग्रन्थस्य, पाणिनिना न पतञ्जलिना रचितस्य ग्रन्थस्य। एषः पतञ्जलिः अष्टाध्याय्यां यानि सूत्राणि सन्ति तानि सूत्राणि अवलम्ब्य विस्तरेण व्याख्यानं कृतवान्। वार्तिकाचार्येण यानि वार्तिकानि रचितानि तानि वार्तिकानि अवलम्ब्यैव प्रायः पाणिनि सूत्राणां व्याख्यानं करोति पतञ्जलिः। अतः
पतञ्जलेः पाणिनिविषये वररुचिविषये च महद्गौरवं विशेषतः पाणिनिविषये पाणिनिं तु तदा तदा स्मरत्येव भगवान् पाणिनिः दर्भपवित्रपाणिः प्राङ्मुखे उपविश्य सूत्राणि प्रणिनाय एकेनापि वर्णेन अनर्थकेन न भवितव्यं किम एता सूत्रेण इति स्मरति पतञ्जलिः। एते त्रयः पाणिनि वररुचि पतञ्जलयः प्रमाणभूताः आचार्याः व्याकरणशास्त्रस्य। इह देशे ये कवयः सर्वे शास्त्रकाराश्च एतैः त्रिभिः मयिभिः यन्निर्णीतं तत् प्रमाणत्वेन अङ्गीचक्रुः। अस्यां व्याकरणपरम्परायां तत्र भवान् भर्तृहरिः वामनजयादित्यौ तत्र भवान् कैयटः सिद्धान्तकौमुद्याः रचयिता भट्टोजिदीक्षितः नागेशभट्टश्च अत्यंतं प्रसिद्धाः। संस्कृत का प्रमुख व्याकरण शास्त्रज्ञ पाणिनि, वररुचि और पतंजलि हैं। इनकी महानता के बारे में हमने जाना। सम्प्रति विषयं प्रवेष्टुं प्रयत्नं कुर्मः। फलके वाक्यद्वयमस्ति। बालः विद्यालयं गच्छति आगच्छ कृष्णा पयः पिब। इदं वाक्यद्वयम् अहं कथयामि, भवन्तः भवत्यश्च अनुकथयन्तु। बालः विद्यालयं गच्छति। आगच्छ कृष्णा पयः पिब। इदं वाक्यद्वयम् अभिप्रेतम् अर्थं बोधयितुं समर्थम्। प्रथमवाक्यमपि अभिप्रेतम् अर्थं बोधयति, द्वितीयवाक्यमपि अभिप्रेतम् अर्थं बोधयति। लोके अभिप्रेतम् अर्थं बोधयितुं वाक्यमेव समर्थं भवति, केवलं पदं न। पदं कंचन अर्थं बोधयेत्। गौः इति कथनेन सा स्नादिमती व्यक्तिः इति ज्ञायते। गौः अस्ति वा नास्ति वा गच्छति वा इति न ज्ञायते। अतः वाक्यस्यैव लोके प्राधान्यम् इति स्थितिः। वाक्ये पदानि भवन्ति। प्रथमवाक्यं परिशीलयन्तु। बालः विद्यालयं गच्छति इति त्रीणि पदानि सन्ति। द्वितीयवाक्ये आगच्छ कृष्णा पयः पिब चत्वारि पदानि सन्ति। वाक्यावयवभूतानि पदानि इति ज्ञातम्। पुनः अपि यदि परिशील्यते पदे वर्णाः सन्ति। बालः इत्यत्र कति वर्णाः सन्ति इति अहं वदामि। कति सन्ति? बालः इत्यत्र कति वर्णाः सन्ति? 4 वर्णाः सन्ति। बालः इत्यत्र 4 वर्णाः। कथम् अयम् उच्चार्यप्रदर्शनीयः भवति? बकारः, आकारः, लकारः, अकारः। विसर्गोऽप्यस्ति। विसर्गस्यापि वर्णत्वेन व्यवहारः क्रियते वैयाकरणैः। तदा अत्र 5 वर्णाः सन्ति इति वक्तव्यं भवति। अत्र पश्यन्तु, ब ल इति वर्णद्वयमस्ति। आकारः अकारश्च इति वर्णद्वयमस्ति। तत्र बकारः लकारश्च व्यञ्जनकोटौ प्रविशति। आकारः अकारश्च स्वरकोटौ प्रविशति। पुनरपि तत्र विसर्गः अस्ति। विद्यालयं गच्छति इत्यत्र यकारात् परः कश्चन वर्णः श्रूयते, सः अनुस्वारः। अयम् अनुस्वारः बालः इत्यत्र श्रूयमाणः विसर्गश्च
किं स्वरः उत व्यञ्जनम् इति संशयः कदाचित् उदेति। यद्यपि वैयाकरणानां सिद्धान्ते विसर्गः अनुस्वारश्च व्यञ्जनधर्ममपि प्राप्नोति स्वरधर्ममपि प्राप्नोति, किन्तु नामान्तरमस्ति एतेषां केषां विसर्ग जिह्वामूलीय उपध्मानीय अनुस्वाराणाम् अयोगवाहाः इति। अयोगवाहाः नाम विसर्गः अनुस्वारः जिह्वामूलीयः उपध्मानीयश्च इति। जिह्वामूलीयस्य उपध्मानीयस्य च श्रवणम् अत्र नास्ति, यद्यपि पयः पिब इत्यत्र प्रदर्शयितुं शक्यम्, इदानीं तद् मास्तु। इदानीम् अत्र यदि परिशीलयामः कोटित्रयं सम्पन्नं, स्वरः व्यञ्जनं तथा अयोगवाहाश्च इति। समस्तं संस्कृतवाङ्मयम् एतैः त्रिभिः प्रकारैः वर्णैः एव व्याप्तमस्ति। एवं तर्हि एते वर्णाः कति सन्ति इति किञ्चित् चिन्तनीयं। यतः प्राकृतभाषासु अक्षराणां गणना अन्या भवति, संस्कृते अक्षराणां गणना अन्या भवति। तत्र पाणिनिशिक्षायाम् उक्तं त्रिषष्टिः चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः। कति वर्णाः सन्ति? त्रिषष्टिः चतुष्षष्टिर्वा इति उक्तम्। कथं त्रिषष्टिः वर्णाः भवन्ति, कथं वा चतुष्षष्टिः वर्णाः भवन्ति इति विस्तरेण वक्तव्यं भवति, किन्तु अत्र केवलं वर्णानां परिचयार्थं संक्षेपेण उच्यते। अस्मिन् वाक्ये स्वरकोटिः अपि अस्ति, व्यञ्जनकोटिः अपि अस्ति इति अहम् उक्तवान्। स्वरे भेदाः एवं सम्भवन्ति, ह्रस्वाः दीर्घाः प्लुताश्च इति। तत्र ह्रस्वाः पञ्चैव, अ इ उ ऋ लृ। एते च दीर्घाः। अत्र ह्रस्वे लकारः श्रूयते, किन्तु अस्य दीर्घरूपता नास्ति, किन्तु प्लुते सर्वे भेदाः अपि सन्ति। अत्र ये पठिताः तेषां भेदाः अत्र सर्वत्रापि दृश्यन्ते। अतः अत्र पञ्च ह्रस्वाः, अष्टौ दीर्घाः, नव प्लुताः भवन्ति। इदं किमर्थं वक्तव्यं? वेदवाङ्मयं परिशीलयन्तु, काव्यानि वा परिशीलयन्तु, तत्र एतेव स्वराः भवन्ति। यद्यपि एतेषां स्वराणां श्रवणं विरलतया एव, यथा अत्र द्वितीयवाक्ये प्लुतः श्रूयते, आगच्छ कृष्णा पयः पिब। अत्र योऽयम् अकारः अस्ति, सः अकारः प्लुतः। अत्र स्वरः श्रूयते आकारः, आगच्छ कृष्णा पयः पिब। अस्मिन् वाक्ये अत्र प्लुतः श्रूयते, अकारः अत्र प्लुतः। बालः इत्यत्र आकारः अस्ति, लकारोत्तरः अकारः अस्ति। तत्र आकारः दीर्घः, अकारः ह्रस्वः। एवञ्च वाक्ये ह्रस्वोऽपि अस्ति, दीर्घोऽपि अस्ति, प्लुतोऽपि अस्ति। यद्यपि व्यवस्थार्थम् अस्माभिः उच्यते ह्रस्वाः दीर्घाः प्लुताः इति, वाक्ये तेनैव क्रमेण
तेषां स्थितिः भवेदिति नास्ति। यतः अस्मिन् वाक्ये आदौ आकारः अस्ति, न हि अकारः। कदाचित् अस्माकं भ्रमः भवति, ह्रस्वः दीर्घः प्लुतः इति एवं व्यवस्था कृता, वाक्यारम्भे सर्वत्रापि आदौ किं भवेत्, ह्रस्वः भवेत्, अनन्तरं दीर्घः भवेत्, अनन्तरं प्लुतः भवेत् इति। तथा नास्ति। केवलं वर्णानां व्यवस्थार्थम् एवं भेदः वैयाकरणैः प्रदर्श्यते। इदञ्च किमर्थम् अहं वक्तुम् उद्युक्तः, आदावेव अहम् उक्तवान्, वाक्यं भवति, वाक्ये पदानि भवन्ति, पदे च वर्णाः भवन्ति इति स्थितिः इति। एतैः वर्णैरेव समस्तं वाङ्मयं व्याप्तम् इत्यपि उक्तम्। एवञ्च यदि वर्णाः सन्ति तदा पदानि भवन्ति, यदि पदानि भवन्ति तर्हि वाक्यानि सिद्ध्यन्ति। यदि वर्णाः एव न सन्ति तदा न पदानि न वाक्यानि। अतः वर्णः एव समस्तस्य वाङ्मयस्य मूलभूतः भवति इति। पूर्वम् इदमपि अहम् उक्तवान्, प्राकृतभाषासु अक्षराणां गणना अन्या भवति, संस्कृते अक्षराणां गणना अन्या भवति इति। तत्र कारणं किम् इति विचारे तत्तद् भाषासु केचन वर्णाः भवन्ति, अन्यासु भाषासु केचन वर्णाः न भवन्ति। यथा संस्कृते ह्रस्व एकारः ह्रस्व ओकारः नास्ति। दाक्षिणात्यानां भाषासु कन्नडभाषा अपि एका। तत्र कन्नडभाषायां ह्रस्व एकारः ह्रस्व ओकारः श्रूयते। किमर्थं? तत्र अस्ति तादृशं पदं, यत्तु इति अस्ति तत्र ह्रस्व एकारः, एके इति पदमस्ति तत्र दीर्घः, वन्ते इति पदमस्ति तत्र ह्रस्वः ओकारः, ओट इति अस्ति तत्र दीर्घः ओकारः। संस्कृते तु पदावयवत्वेन कुत्रापि ह्रस्व एकारस्य ह्रस्व ओकारस्य श्रवणं न भवति। अतः एव संस्कृते ह्रस्व एकारः ह्रस्व ओकारः नास्ति। एवञ्च किं सिद्धं, तत्तद् भाषानुगुणेनैव अक्षराणां परिगणना इति। अतः संस्कृते एतावन्तः स्वराः 22 स्वराः, तथैव 33 व्यञ्जनानि भवन्ति। वर्गीयव्यञ्जनानि 25, अवर्गीयव्यञ्जनानि 8, आहत्य 49 वर्णाः भवन्ति। एते च वर्णाः काव्यादिषु श्रूयन्ते। पुनः 4 यमवर्णाः सन्ति, ते च यमवर्णाः वेदे एव प्रसिद्धाः। अपरः लकारः अस्ति, अग्निमीळे पुरोहितम् इति वेदे श्रूयते। अयं लकारः विशेषेण वेदेव श्रूयते इति कृत्वा लौकिकभाषायां तस्य प्रयोगः विरलः। अतः अत्र 49 वर्णाः लौकिकभाषावयवत्वेन इदानीम् अस्माभिः गृह्यन्ते। किन्तु शिक्षायां तु 63 चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः इति उक्तम्। एतैः वर्णैः सह यदि यमवर्णाः अपि योज्यन्ते तदा 63, लकारोपि यदि योज्यते तदा 64। किमर्थं 63 चतुष्षष्टिर्वा इति चेत् लकारः अन्येषु वेदेषु नास्ति। यद्यपि कृष्णयजुर्वेदे आरण्यके सहवै प्रश्ने क्वचित् लकारः श्रूयते, किन्तु सर्वेषु वेदेषु लकारः न श्रूयते इति कृत्वा 63 चतुष्षष्टिर्वा इति उक्तम्। एवञ्च लौकिकसंस्कृतभाषायां पदावयवत्वेन श्रूयमाणाः वर्णाः 49 इति। अग्रिमपाठे विस्तरेण विषयं परिशीलयामः। लौकिक संस्कृत भाषा में स्वर, व्यंजन और अयोगवाह आदि सब मिलकर 51 वर्णों का प्रयोग किया जाता है।
अद्यापि नोज्झति हरः किल कालकूटम् कूर्मो बिभर्ति धरणीं खलु पृष्ठभागे अंभोनिधिर्वहति दुर्वह वाडवाग्निम् अंगीकृतं सुकृतिनः परिपालयन्ति अद्यापि नोज्झति हरः किल कालकूटम् कूर्मो बिभर्ति धरणीं खलु पृष्ठभागे अंभोनिधिर्वहति दुर्वह वाडवाग्निम् अंगीकृतं सुकृतिनः परिपालयन्ति अंगीकृतं सुकृतिनः परिपालयन्ति अंगीकृतं सुकृतिनः परिपालयन्ति सुभाषितस्य अन्तिमम् इदं चरणम् अत्र महात्मनां स्वभावः वर्णितः देवाः दैत्याश्च सम्भूय समुद्रमथनं कृतवन्तः तस्मिन् काले विषं समुत्पन्नं मन्दरपर्वतः मध्ये निममज्ज वाडवाग्निः समुत्पन्नः तदा भगवान् ईश्वरः समागत्य विषं पीतवान् भगवान् विष्णुः कूर्मः भूत्वा मन्दरपर्वतं धृतवान् समुद्रः वडवाग्निं स्व उदरे एव स्थापितवान् समुद्रमथनकाले एते इदं सर्वमपि कृतवन्तः किन्तु अद्यापि ते इदं सर्वमपि न त्यक्तवन्तः अर्थात् शिवः विषं बहिः न उद्गीर्णवान् विष्णुः मन्दरपर्वतं न त्यक्तवान् न किन्तु स्वपृष्ठे एव स्थापितवान् समुद्रः अद्यापि वडवाग्निं धरत्येव महात्मनाम् एषः स्वभावः यत् अंगीकृतं कार्यं ते कदापि न त्यजन्ति सदा परिपालयन्त्येव। सुभाषित का अर्थ समुद्र मंथन के समय पिया हुआ कालकूट विष को भगवान शंकर आज भी अपने गले में धारण किए हुए हैं। कूर्मावतार के समय से ही भगवान विष्णु पृथ्वी को आज भी अपने पीठ में रखे हुए हैं। समुद्र अपने वाडवाग्नि को आज भी अपने अंदर ही रखे हुए हैं। महापुरुष स्वीकृत कार्य का परिपालन जीवन भर करते हैं। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।